नमो नमः। पूर्वं वयं इष्टाभ्यां सर्वं ज्ञातुं सूत्रं दृष्टवन्तः। अद्य वयं करणकोटियोगे दृष्टे भुजे च ज्ञाते पृथक्करणसूत्रं द्रक्ष्यामः। तस्य उदाहरणं पश्यामः। यदि समभुवि वेणुर्द्वित्रिपाणिप्रमाणः गणकपवनवेगादेकदेशे सुभग्नः भुवि नृपमितहस्ते श्वङ्गलग्नं तदग्रं कथयकदिषु मूलादेशभग्नः करेषु। तर्हि अत्र यदि कस्मिंश्चित् समभुवि एकः वंशः अस्ति, तत् समभुवि एकः वंशः अस्ति, द्वित्रिपाणिप्रमाणः अस्ति। तर्हि हे गणक पवनवेगात् सः एकदेशे भग्नः एवं भग्नं जातम्, इतः तस्य भग्नं जातम्, एवं सः अत्र पतितः। भुवि नृपमितहस्ते श्वङ्गलग्नं तदग्रं भुवि नृपमितहस्तेषु तस्य अग्रं लग्नं कथय कतिषु मूलादेशभग्नः करेषु। तर्हि कतिषु मूलादेशः करेषु भग्नः इति वद। तर्हि अत्र सूत्रमस्ति वंशाग्रमूलान्तरभूमिवर्गो वंशोद्धृतस्तेन पृथग्युतोनौ वंशौ तदर्थे भवतः क्रमेण वंशस्य खण्डे श्रुतिकोटिरूपे। वंश अग्र तथा मूल अंतर भूमेः वर्गः वंशः नाम सः वंशेन उद्धृतः वंशोद्धृतस्तेन पृथग्युतोनौ तत् पृथक् पृथक् द्विवारं युतोनौ वंशौ तदर्थे तस्मिन् वंशौ पृथक् युतोनौ तदर्थे क्रमेण वंशस्य खण्डे भवतः तौ श्रुतिकोटिरूपे। नाम अत्र स्वरूपं कथमस्ति? एतत् यदस्ति अग्रमूलान्तरभूमिः सा तद् भुजः। वंशः इत्युक्ते कोटिकर्णानां योगः इत्युक्ते एतत् कोटि तथा यद् भग्नं जातं तावत् तत् कर्णः, एतयोः योगः मिलित्वा वंशः जातः किल। तर्हि तत् साधयित्वा पश्यामः। अस्य वर्गो तथा अत्र अष्ट इति लब्धम्, अष्ट द्वात्रिंशत् तथा द्वात्रिंशत् अष्टौ ऊनम् अत्र युतम् तत्र द्वादश सहस्रं चत्वारिंशत् वंशस्य खण्डे श्रुतिकोटिरूपे श्रुतिकोटि द्वादशति तर्हि अत्र पुनः एकवारं पश्यामः। वंश अग्रमूल अन्तरभूमिवर्गः वंशेन उद्धृतः ततः वंशेन ऊनयुत अर्धितौ खण्डे श्रुतिकोटिरूपे स्याताम्। तर्हि अग्रिमपर्याये वयं भुज तथा कर्णयोगं दृष्ट्वा तथा कोटिं च ज्ञात्वा पृथक्करणसूत्रं द्रक्ष्यामः। नमो नमः।